स्वयं चिन्तनम् डब्बुः नाम एकः शृगालः कस्मिंश्चित् वने आसीत्। एकदा सः एकं सिंहं तस्य गुहायाः निर्गच्छन्तम् अपश्यत्। झटिति डब्बुः गुहायाः अन्तः प्राविशत्। तत्र सिंहेन खादितं मृगस्य मांसशेषम् अपश्यत्। डब्बुः तं मांसं संतोषेन खादितवान्। प्रतिदिनं एतादृशं रुचिकरमांसं लभेत् इति मम इच्छा इति चिन्तितवान् डब्बुः। रुचिकरस्य मांसस्य भक्षणात् मनसा तृप्तिम् अनुभूतः डब्बुः गुहायाः बहिः आगत्य आकाशं दृष्ट्वा तस्य प्रियतमं गीतं गायन् चलन् आसीत्। तस्य मनः आनन्दमयचिन्तनेषु मग्नम् आसीत्। चलन् डब्बुः अकस्मात् कुत्रापि अपतत्। धम् इति ध्वनिः आगच्छत्। डब्बुः आत्मानं परितः दृष्टवान्। सः एकस्मिन् कूपे पतितवान्। दृष्ट्या कूपे जलं न्यूनम् आसीत्। एतस्मिन् स्थले कूपः अस्ति इति डब्बुना पूर्वमेव ज्ञातम्। परन्तु अद्य तस्य मनः अन्यत्र आसीत्, तस्मात् तेन कूपे पतितम्। सः आत्मनि कुपितवान्, अपि च कूपात् निर्गन्तुं बहु प्रयत्नं कृतवान्। किन्तु कूपस्य भित्तिः स्निग्धा आसीत्, अतः सफलतां न प्राप्तवान्। सः कस्यचित् आगमनाय प्रतीक्षते स्म। अल्पसमयानन्तरम् अकस्मात् डब्बुः एकं ध्वनिम् अशृणोत्। सः उपरि दृष्टवान्। तत्र लाड्ला इति नामकम् अपश्यत्। कूपस्य अन्तः किं करोति भवान् इति पृष्टवान् लाड्ला। लाड्ला एकः मुग्धः अजः आसीत्। सः सर्वस्यापि विश्वासं करोति स्म। डब्बुः लाड्लाम् उपयुज्य बहिः आगन्तुं निश्चितवान्। डब्बुः लाड्लां प्रति एवम् अवदत्। भवान् न जानाति वा, उत्तरबिहार् प्रदेशे अनावृष्टिः अस्ति। तदर्थमेव अहं जलं मम उपयोगाय रक्षितवान्। एवं वा, अहम् एतस्मिन् विषये किमपि न श्रुतवान् इति प्रत्यवदत् मुग्धः अजः। आम्, शान्तारामः काकः अद्य प्रातः तत् स्थलं गत्वा अनावृष्टिं दृष्टवान्, अपि च मामपि एतां वार्ताम् असूचयत्। अतः एव अहं कूपे पतितवान् इति डब्बुः लाड्लां प्रति उक्तवान्। अहो, कीदृशी भयङ्करा वार्ता इति वदन् अजः कूपे सहसा अकूर्दत्। यावत् अजेन कूपे पतितं, तावदेव डब्बुः अजस्य शृङ्गयोः उपरि पादौ स्थापयित्वा कूपात् बहिः आगतवान्। डब्बुः प्रतारितम् अजं प्रति हसन् उक्तवान्, मूर्ख, उत्तरप्रदेशे अतिवृष्टिः अस्ति। एतदपि अज्ञात्वा मम कथायां विश्वासं कृत्वा कूपे त्वया पतितम्। इतः परं जनाः कूपमण्डूकन्यायः इति अनुक्त्वा कूपाजः न्यायः इति वदिष्यन्ति। स्तम्भितः अजः अचिन्तयत्। कस्यापि भाषणे विश्वासः न करणीयः। स्वयमेव पठित्वा श्रुत्वा चिन्तयित्वा च एव किमपि कार्यं करणीयम् इति।